इमावयामि स्थापयामि। ओम पद्माय नमः। पद्मामावयामि स्थापयामि। ओम सच्चय नमः। शचीम आवाहयामि स्थापयामि। ओम मेधाय नमः। मेधाम आवाहयामि स्थापयामि। ओम सावित्रे नमः। सावित्रीम आवाहयामि स्थापयामि। ओम विजयाय नमः। विजयाम आवाहयामि स्थापयामि। ओम जयाय नमः। जयाम आवाहयामि स्थापयामि। ओम देवसेनाय नमः। देवसेनाम आवाहयामि स्थापयामि। ओम स्वदाय नमः। स्वधाम आवाहयामि स्थापयामि। ओम स्वाहाय नमः। स्वाहाम आवाहयामि स्थापयामि। ओम मातृभ्यो नमः। मातॄन् आवाहयामि स्थापयामि। ओम लोकमातृभ्यो नमः। लोकमातॄन् आवाहयामि स्थापयामि। ओम धृते नमः। धृतीम् आवाहयामि स्थापयामि। ओम पुष्टे नमः। पुष्टीम् आवाहयामि स्थापयामि। ओम तुष्टे नमः। तुष्टीम् आवाहयामि स्थापयामि। ओम आत्मनः कुलदेवतायै नमः। तुमच्या कुलदेवतेचं नाव घ्या। श्री कुलदेवतायै नमः। श्री कुलदेवताम् आवाहयामि स्थापयामि। ओम ब्राह्मे नमः। ब्राह्मीम् आवाहयामि स्थापयामि। ओम माहेश्वरे नमः। ओम माहेश्वरीम् आवाहयामि स्थापयामि। ओम कौमारे नमः। कौमारीम् आवाहयामि स्थापयामि। ओम वैष्णवे नमः। वैष्णवीम् आवाहयामि स्थापयामि। ओम वाराहे नमः। वाराहीम् आवाहयामि स्थापयामि। ओम इंद्राण्ये नमः। इंद्राणीम् आवाहयामि स्थापयामि। ओम चामुंडायै नमः। चामुंडान् आवाहयामि स्थापयामि। ओम गणपतये नमः। गणपतीम् आवाहयामि स्थापयामि। ओम दुर्गाय नमः। दुर्गाम् आवाहयामि स्थापयामि। ओम क्षेत्रपालाय नमः। क्षेत्रपालम् आवाहयामि स्थापयामि। ओम वास्तोष्पते नमः। वास्तोष्पतीम् आवाहयामि स्थापयामि। ओम क्षेत्रपालाय नमः। क्षेत्रपालम् आवाहयामि। बस।